ॐ अन्नपूर्णाय नमः। ॐ शिवाय नमः। ॐ देव्यै नमः। ॐ भीमाय नमः। ॐ पुष्णे नमः। ॐ सरस्वत्यै नमः। ॐ सर्वज्ञाय नमः। ॐ पार्वत्यै नमः। ॐ दुर्गाय नमः। ॐ शर्वाण्यै नमः। ॐ शिववल्लभाय नमः। ॐ वेदवेद्याय नमः। ॐ महाविद्याय नमः। ॐ विद्यादात्रे नमः। ॐ विशारदाय नमः। ॐ कुमार्यै नमः। ॐ त्रिपुराय नमः। ॐ बालाय नमः। ॐ लक्ष्म्यै नमः। ॐ श्रियाय नमः। ॐ भयहरिण्यै नमः। ॐ भवानिन्यै नमः। ॐ विश्वजनन्यै नमः। ॐ विष्णुजनन्यै नमः। ॐ ब्रह्मादिजनन्यै नमः। ॐ गणेशजनन्यै नमः। ॐ शक्त्यै नमः। ॐ कुमारजनन्यै नमः। ॐ शुभाय नमः। ॐ भोगप्रदाय नमः। ॐ भगवत्यै नमः। ॐ भक्ताभीष्टप्रदायिन्यै नमः। ॐ भवरोगहराय नमः। ॐ भव्याय नमः। ॐ शुभाय नमः। ॐ परममङ्गलाय नमः। ॐ भवानी नमः। ॐ चञ्चलाय नमः। ॐ गौर्यै नमः। ॐ चारुचन्द्रकलाधराय नमः। ॐ विशालाक्ष्यै नमः। ॐ विश्वमात्रे नमः। ॐ विश्ववन्द्याय नमः। ॐ विलासिन्यै नमः। ॐ आर्याय नमः। ॐ कल्याणनिलयाय नमः।